श्री हरये नमः। मुदा सुरौघैः त्वमुदारसम्मतैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलोखलेलगन् अदूरतो द्वौ ककुभावुदैक्षताः कुबेरसूनुः नलकूबराभितः परो मणिग्रीव इति प्रथां गतः महेश सेवाधिगतश्रियोन्मदौ चिरं किल त्वद्विमुखावखेलताम् सुरापगायां किल तौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ सनारदौ भवत्पदैकप्रवणो निरैक्षत भिया प्रियालोकमुपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तौ ककुभात्मतां चिरं हरिं निरीक्ष्यात पदं स्वमाप्नुतम् इतीरितौ तौ भवती क्षणस्पृहां गतौ व्रजान्ते ककुभौ बभूवतुः अतन्द्रमिन्द्रद्रुयुगं तथाविधम् समेयुषामन्थरगामिना त्वया तिरायितो लूखलरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिशाकिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणाद् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमाद् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् ततस्तरुद्धारणदारुणारव प्रकम्पि सम्पाति निगोपमण्डले विलज्जित त्वज्जननी मुखेक्षिणा व्यमोक्षिनन्देन भवान् विमोक्षतः महीरुहोः मध्यगतो बकार्भको हरेः प्रभावादपरिक्षतोऽधुना इति ब्रुवाणैः गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।